గోవింద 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 वेंकटाचलक्षेत्रे अस्मिन् वर्तमानेन व्यावहारिकचान्द्रमानेन प्रभवादिषष्टि संवत्सराणां मध्ये श्रीपराभवनाम संवत्सरे दक्षिणायने ग्रीष्मऋतौ आषाढमासे शुक्लपक्षे चतुर्थ्योपरि पञ्चम्यां शुभतिथौ वासरः स्थिरवासरेक्तायां शुभ नक्षत्र शुभयोग शुभकरण शुभमुहूर्त एवं गण विशेषण विशिष्टायाम् अस्यां शुभतिथौ अस्य देवदेवस्य भगवतो नारायणस्य अखिलहेज प्रत्यनीक कल्याण गुणाकरस्य अवाप्त समस्त कामस्य निखिल जगदुद्भवस्थिति सर्वसंहारकारणस्य सर्वकैङ्कर्याणरक्त भुजगशयन सायन सर्वज्ञस्य सर्वशक्ते सर्वनियामकस्य स्त्रीभूनीला करकमल संवाक्यमान चरण नलिन जुगलस्य श्रीवैखानस प्रशंसमान पंचविध व्यूहात्मकस्य सासुजप प्रार्थना सार्थकीकरण चरण वैभवोद्भासितस्य सेव्यमान मुनिजन हृदयारविंद निवास रसिकस्य भगवतः श्री भूनीलासमेतस्य श्री कल्याण वेंकटेश्वर स्वामिनः प्रीत्यर्थो तिथिनान्तර प्रयुक्त साक्षात्कार वैभवोत्सवं गरिष्यमानः द्वितीय दिने प्रातः काले स्वामिनः विशेषस्तपनाख्यं गरिष्यमानः द्रव्यशुद्ध्यर्थं मण्डपशुद्ध्यर्थो सर्वोपकरणशुद्ध्यर्थं शुद्धि पुण्याहवाचनं करिष्यन् आदौ निर्विघ्नेन परिसमावाप्त्यर्थो विश्वक्सेनाराधनं करिष्यमानः तदङ्ग कलशाराधनं करिष्ये ओम धारासु शब्दमानसे सुधरस्य परिपूरतेजो अवोमुकुर्णं प्रतिपादयित्य कृणोमि सत्तागं जलगं शर्मा इदमापस्य वाचपतमाच्चां दाशां दतमासु भासुपतमा पूता पूततमा पुण्या पुण्यतमा मेध्या मेध्यतमा मृदा मृतरता पूता ब्रह्म पवित्रेण भूता सूर्यस्य रश्मिभिः करके पाञ्चभौतिकमावाहयामि जले सर्वतीर्थजलमावाहयामि सर्वतीर्थजलं पुण्यं पावनं सर्वकारणम् इष्टपादोद्भवं सत्यं सर्वमङ्गलदायिना ब्रह्मणा समृतं विद्यामन्त्रभूतं च वावः कावेरी तुङ्गभद्रा च कृष्णवेणी च गौतमी भागीरथी च विख्याता पञ्चगङ्गा प्रकीर्तिता ॐ एते शतं वर्णये सहस्रं यज्ञयापासावितदाः पुरत्रा तेभ्यो नैन्द्रत्रिमिदोदिमिर्विश्वे देवा अमन्दन्दवरदस्वस्य अस्मिन् कुम्भे वर्णमावाहयामि प्रचेतसमावाहयामि रक्ताम्बरधरमावाहयामि याजपजमावाहयामि आधारे पृथिवीमावाहयामि धारायां वाजमावाहयामि कूर्चे तरपतिमावाहयामि पार्श्वयोः अग्निमावाहयामि वायुमावाहयामि कुक्षौ आकाशमावाहयामि गन्धे पृथिवीमावाहयामि आवाहिति देवताभ्यो नमः इदमासनं वरुणाय नमः आसनं समर्पयामि पाद्यं समर्पयामि वरुणाय नमः अर्घ्यं समर्पयामि वरुणाय नमः आचमनीं समर्पयामि स्नानवस्त्रप्लोतवस्त्रोत्तरीयार्धं मक्षदां समर्पयामि वरुणाय नमः पुष्पाणि समर्पयामि वरुणाय नमः दिव्यश्रीचन्दनमालेपयामि वरुणाय नमः धूपमाघ्रापयामि वरुणाय नमः प्रत्यक्षदीपं दर्शयामि वरुणाय नमः यथा भागाः कदलीफलां पानीयं ताम्बूलं सर्वोपचारां समर्पयामि वरुणाय नमः नीराजनं दर्शयामि वरुणाय नमः पानीं ताम्बूलं सर्वोपचारां समर्पयामि सुधीश्वराय विद्महे पाशहस्ताय धीमहि तन्नो वरुणः प्रचोदयात् सर्वोपचारां समर्पयामि आधो निर्विघ्नेन परिसमावाप्त्यर्थं विश्वक्सेनाराधनं करिष्ये विश्वक्सेनं दगलविभुषप्रौढहेन्यादिरादं मुद्राचक्रे करतलयुगे शङ्खदण्डो दधानो मेघश्यामं दमनमकरं वेदवस्त्रं शुभाङ्गं ध्यायेत्येवं विदितधनजं भोत्रपत्या समेतो ओमाग्नेयो यस्माद्विदामहे त्वा विश्वे ददात्वं मयितो न शम्भो वैराजं तेजोदन्निधत्तां प्रेक्षामदेशोपदानाम् यामे सत्तां दधातु
पद्माकारमण्डले ओम भूः विश्वक्ते नमावाहयामि ओम भवत्यान्तमावाहयामि ओगन्धवहारमावाहयामि ओम भूर्भवत्वहामितमावाहयामि सूत्रवती सूत्रवतीमावाहयामि सूत्रवती श्री विश्वक्सेनाय नमः इदमाशनो पाद्यं समर्पयामि विश्वक्सेनाय नमः अर्घ्यं समर्पयामि आचमनीयं समर्पयामि स्नानप्लोत वस्त्रोत्तरीयार्धो अक्षतां समर्पयामि पुष्पाणि समर्पयामि दिव्यक्री चन्दनमालेपयामि सूत्रवती श्री विश्वक्सेनाय नमः धूपमाघ्रापयामि प्रत्यक्षदीपं दर्शयामि यथा भागाः कदलीफलां पानीयं ताम्बूलं सर्वोपचारां समर्पयामि सेनानाथाय विद्महे विश्वक्सेनाय धीमहि तन्नश्चान्त प्रचोदयात् विश्वक्सेनाय नमः सर्वोपचारां समर्पयामि नीराजनं दर्शयामि विश्वक्सेनस्मृतो राजा भगवान् सर्वकर्मणः तस्मानानमभाषित कर्मणां विघ्नसां तजेत् आरम्भे कर्मणां मृत्युं विघ्नानामृतमाप्यजा कुर्यात् सपरिवारं विश्वक्सेनस्य भोजनो भवप्रणग्नाथः सुपुण्यं पुण्याहं वादयिष्ये राज्यतां सुपुण्याहं करोमि कुरप्वा स्वस्ति प्रोक्षित प्रजापति प्रीतां भगवान् प्रजापतिः साम्यं दुघोरा निशाम्यं दुपापा निशाम्यं द्वाधीतयः शुभानि वर्धन्तां शुभानि साम्यं दुघोरा निशाम्यं दुपापा निशाम्यं द्वाधीतयः शुभानि वर्धन्तां शुभानि शाम्यं दुघोरा निशाम्यं दुपापा निशाम्यं द्वाधीतयः शुभानि वर्धन्तां शुभानि ओमतो देवा अवन्तनो यतो विष्णुर्विचक्रमे पृथिव्याः सप्तधामभिः इदं विष्णुर्विचक्रमे त्रेधानि तदेवतो समोढमस्य भागं सुरे त्रीणि पदा विचक्रमे विष्णुर्गोपा अदाभ्याम् ततो धर्माणि धारयन् विष्णोः कर्माणि पश्यत यतो व्रतानि पद्मते इन्द्रस्य यज्ञसखा तद्विष्णोः परमं पदकं तदा पश्यन्ति होरजः दिवीव चक्षुरा ततो तद्विप्राहो विपन्यवो जाग्रवागं दस्यमिन्द्रते विष्णोर्यः परमं पदं द्रविणोदाद्रविणसस्तुरस्य द्रविणोदास्सनरस्य प्रियं दतो द्रविणोदा वीरवतीमिषन्नो द्रविणोधारातते दीर्घमायुः सविता पश्चात्तात् सविता पुरस्तात् सवितोधरात्तात् सविता धरात्तात् सवितानस्वत सर्वदा सवितानो राजता दीर्घमायुः नवो नवो भवति जायमानो हन्नां केतुरददामेत्यग्रे भागं देवेभ्यो विदधात्यायं प्रचन्द्रमा स्थिरति दीर्घमायुः श्रिये जातः भद्रं कर्णे विशृणयाम देवाः शतमिन्न शिरसो अन्ति देवा जत्राणश्चक्र जरसं तनूनां पुत्रासो जत्रा पितरो भवन्ति मानो मध्यारेर्हतां अदितिर्जोरदितिरन्तरिक्षमदितिर्माता सविता सपुत्रः विश्वे देवा अदितिर्पञ्चजनामदितिर्जातमदितिर्जनेपो यत्पुण्यन्नक्षत्रं तद्भट्कुर्वेदोऽव्यः यथा वै सूर्यमुदेति अथ नक्षत्रन्नैति यावति तत्र सूर्यो गच्छेत् यत्र च खण्यं पश्येत् तावत् कुर्वीत यत्कारी स्यात् पुण्याः एव कुरुते ओम भूहत्य पूर्वोक्तयवङ्गनविशेषण विशिष्टायामस्यां सुपतितो अस्य देवदेवस्य भगवतो नारायणस्य श्रेयपदे वृद्धोत्तमस्य श्रीमदखिलाण्डकोटिब्रह्माण्डनायकस्य श्रीभूमिनीलासमेतस्य श्रीकल्याण वेङ्कटेश्वरस्वामिनः प्रीत्यर्थं त्रिदिनाद्वरप्रयुक्त साक्षात्कार वैभवोत्सवं कर्म करिष्यमानः द्वितीयदिने प्रातःकाले स्वामिनः विशेषस्तपनाख्यं कर्म करिष्यमानः द्रव्यसुत्यर्थं मण्डपसुत्यर्थो सर्वोपकरणसुत्यर्थं शुद्धि पुण्याह वाचनकर्मणि पुण्याहं भवन्तो ब्रुवन्तो पुण्याहं भवन्तो ब्रुवन्तो पुण्याहं भवन्तो ब्रुवन्तो स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नष्टारक्षोरिष्टनेमिः
स्वस्ति नो बृहस्पतिर्ददातु ओम भूतपूर्वोक्तेवङ्गनविशेषणविशिष्टायामक्ष्यां सुपतितोऽस्य देवदेवस्य भगवतो नारायणस्य श्रियपदे बृहत्तमस्य श्रीमद्गलाण्डकोटिब्रह्माण्डनायकस्य श्री भूमिनीलासमेतस्य श्री कल्याणवेङ्कटेश्वरस्वामिनः प्रीत्यर्थं त्रिदिनाब्दप्रयुक्तसाक्षात्कारवैभवोत्सवं कर्म करिष्यमाणः द्वितीयदिने प्रातःकाले स्वामिनः प्रीत्यर्थो विशेषस्तमनाख्यं कर्म करिष्यमाणः द्रव्यसुत्यर्थं मण्डपसुत्यर्थं सर्वोपकरणसुत्यर्थं शुद्धिपुण्याहवादनकर्मणि पुण्याहं ध्वत्यं भवन्तो अप्रभन्तो कर्मणे वस्ते पुण्याहं ध्वत्यं भवन्तो अप्रभन्तो पुण्याहं ध्वत्यं भवन्तो अप्रभन्तो रुध्यास्महव्ये नमसोपसत्य मित्रं देवं मित्रधेयन्नास्तु अनोराधानभिषा वर्धयन्तः शतञ्जीवेम शरदशवीराः ओम भूतपूर्वोक्तेवङ्गनविशेषणविशिष्टायामस्यां शोभातितो अस्य देवदेवस्य भगवतो नारायणस्य श्रियपदे बृहत्तमस्य श्रीमद्गलाण्डकोटि ब्रह्माण्डनायकस्य श्रीभूनीला दिव्यमहिषी समेतस्य श्री कल्याणवेङ्कटेश्वरस्वामिनः प्रीत्यर्थं त्रिदिनाब्दप्रयुक्तसाक्षात्कार वैभवोत्सवं कर्म करिष्यमाणः द्वितीयदिने प्रातःकाले स्वामिनः प्रीत्यर्थो भक्तजनमनोभीष्टफलसिद्ध्यर्थं स्वामिनः विशेषस्तपनाख्यं कर्म करिष्यमाणः द्रव्यसुत्यर्थं मण्डपसुत्यर्थं सर्वोपकरणसुत्यर्थं लोकक्षेमार्थो शुद्धिपुण्याहवाचनकर्मणे पुण्याहं वृद्धिं भवन्तो अब्रुवन्तो पुण्याहं वृद्धिं भवन्तो अब्रुवन्तो पुण्याहं वृद्धिं भवन्तो अब्रुवन्तो वृद्धिः समृद्धिः पुण्याः समृद्धिः आपोहिष्टामयो भवस्थान ओर्जे दधातना महेरनादिचक्षसे योऽवस्तिवतमोर्हस्तस्य भादयते हना उहतीरिव मातरः तस्मा अरङ्गमामभोजस्य क्षया जजिन्वथा आबोधन यथा जनः हिरण्यवर्णा स्वतयः पावकाजासु जातः कस्य भोजास्विन्द्रः अग्नेया गर्भं दधिरे विरूपास्तान आपस्यग्स्यो न भवन्तु दिविश्रयस्वान्तरिक्षे तस्व पृथिव्या सम्भव ब्रह्मवर्चजपति ब्रह्मवर्चजाय पवमानस्व वर्जनः पवित्रेण विचर्हणिः यः पोताश पुनातु मां पुनं तमादेव जनाः पुनं तमनवो धिया पुनं त विश्व आजवः जातवेदः पवित्रवत् पवित्रेण पुनाहि मां शुक्रेण देवदीज्यते अग्ने क्रत्वा क्रतो गुम्रण यत्ते पवित्रमर्त्यसि अग्ने विततमन्तरा ब्रह्मतेन पुनीमहे उभाभ्यां देवसवितः पवित्रेण सवेन च इदं ब्रह्म पुनीमहे वैश्वदेवी पुनती देव्यागात् यस्यै भक्वे स्तनवो वेदभृष्टाः तजामतं तस्य धामाध्येषु वयग्गुश्यामपतजोरयीनाम् वैश्वानरो रश्मिभिर्मा पुनातु वातः प्राणेन शिरोमयो भूः द्यावा पृथिवी पयः पयोभिः रतावरी यज्ञिये मा पुनीता बृहद्भिस्तवितश्रुभिः वरिहिष्टेर्देवमन्वभिः अग्ने दक्षैः पुनाहि माम् येन देवा अपुनता येनापो दिव्यङ्गसः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे यः पावमानीरथीति ऋषिभिः संहृतकुन्दसो सर्वगुंसबोधमश्नाति स्वधितं मातरिश्वना पावमानीर्यो अध्येति ऋषिभिः संहृतकुन्दसो सर्वगुंसबोधमश्नाति स्वधितं मातरिश्वना पावमानीर्यो अध्येति ऋषिभिः संहृतकुन्दसो तस्मै सरस्वती दुहे क्षीरगुन्धर्पिर्मधूदकम् पावमाने स्वस्त्ययने सुदुघाहि पयस्पतिः ऋषिभिः संहृतो रथः ब्राह्मणेष्वमृतकम् हितम् येन देवाः पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तु माम् प्राजापत्यम् पवित्रो
शतोऽध्यामगम् हिरण्मयो तेन ब्रह्मविदो वयम् भूतम् ब्रह्म पुनीमहे इन्द्रस्य नेति सह मा पुनातु सोमस्वस्त्या वरुणः समीच्या यमो राजा प्रमुरुणाभिः पुनातु माम् जातवेदामोर्जयम् च पुनातु तत्संयोरावृणीमहे गातं यज्ञाय गातं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं दिगातु भेषजम् शन्नो अस्तु द्विपदे सञ्जुषुष्पदे ॐ शान्तिः प्राच्यां दिहि देवार्त्विजो मार्जयन्ताम् दक्षिणायां दिशि मासाः पितरो मार्जयन्ताम् प्रतीच्यां दिशि गृहा पथवो मार्जयन्तामुदीच्या दिश्यामवोषधजो वनस्पतजो मार्जयन्ताम् ऊर्ध्वायां दिशि यज्ञसंवत्सरो यज्ञपतिर्मार्जयन्ताम् अधोधराधरैर्नागेभ्यो मार्जयन्ताम् वास्तोपदे प्रतिजानी हत्वान् वा वेदो अनमेवो भवानः शुभगुंसमो वरदाय नमः विश्वक्सेनाय नमः पुरप्पाद्वर्गादिमनेन्द्रोऽप्या वरदाय विश्वक्सेनाय नमः सर्वोपचारां समर्पयामि शोभनार्थं क्षेमाय वरदागमनाय स्वामिनः प्रीत्यद्रव्यदेवार्चनं कृत्ये सुचीवो हव्यामरदस्तुते नागं दिगम्य नामद्धरगं ददिप्यः मृतेन हितमृतधाप आयं दजन्मानदजपावक मध्ये ग्राजाहि विदे ग्रानाविदनिहोदा दत्यप्रजि कृते सामवेदमावाहयामि प्राच्यान्दिरि कोर्देत्वा वाजवत्तो वाजवत्त देववत्त विदा प्रार्पय दत्रेष्टतमाय कर्मणे दत्नेजुर्वेदमावाहयामि दक्षिणे सिन्नो देवी रवित्रयावो भवन्तु पीतये नयो रवित्रावन्तनः क्षीरे अधर्मवेदमावाहयामि अग्निमीले पुरोहितं यज्ञस्या देव मृत्युजो होदार्न तथातावं मधुर्ऋग्वेदमावाहयामि हरिद्रायां श्रिये धातश्रियानिरीयाच श्रियं वयोजनद्रव्यो ददाति श्रीमधानामृतत्वमायं भवन्तसामिषामिदत्रो हरिद्रायां श्रीमावाहयामि गन्धे मेदिनी देवी वसुन्धरा ताप्तसुधा देवी वासवी ब्रह्मवर्चस पितृनागं द्रोत्तर्मिट्टर्मणः गन्धे पृथिवीमावाहयामि आवाहि देवताभ्यो नमः इदमासनो आवाहि देवताभ्यो नमः आसनं निरूपयामि भाज्यं निरूपयामि अर्घ्यं निरूपयामि आचमनं निरूपयामि स्नानप्लोत वस्त्रोत्तरीयार्धम् अक्षतां समर्पयामि यथा भागाः दिव्या परिमल धूपमाग्रापयामि दीपं दर्शयामि यथा भागाः फलोपहारं निवेदयामि पानीयं समर्पयामि नीराजनं दर्शयामि ओं नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् नीराजनानन्तरं शुद्ध आदिवरें समर्पयामि जय रमा रमण गोविन्दो हर कांताय कल्याण निधये निधयेर्थिनां श्रीवेंकट निवासाय श्रीनिवासाय ते नमः अस्यां शुभतिथो अस्य देवदेवस्य भगवतो नारायणस्य श्रियःपतेः पुरुषोत्तमस्य श्रीमतो अखिलांड कोटि ब्रह्मांड नायकस्य परा व्यूह विभव अंतर्यामी अर्चा स्वरूपिणः श्री भूमि नीला समेतस्य श्री कल्याण वेंकटेश्वर स्वामिनः प्रीत्यर्थं साक्षात्कार वैभवोत्सवं करिष्यमानः द्वितीय दिने प्रातः काले स्वामिनः प्रीत्यर्थं विशेषः स्नपनं करिष्यमानः अस्य यजमानस्य गोत्रोद्भवस्य
కోటి సహ కుటుంబానాం క్షేమ స్థైర్య ధైర్య వీర్య విజయ అభయ ఆయు ఆరోగ్య ఐశ్వర్య అభివృద్ధ్యర్థం ధర్మార్థ కామ్యమోక్ష చతుర్విధ పురుషార్థ ఫల సిద్ధ్యర్థం స్వామినః తృప్త్యర్థం చెప్పండి విశేష స్నపనం ఆచార్య ముఖేన అహం కారయిష్యే సర్వం శ్రీ శ్రీనివాసార్పణమస్తు. చక్కగా నమస్కారం చేసి శ్రియ కాంతాయ కళ్యాణ నిధయే నిధయేర్దినాం శ్రీవేంకట నివాసాయ శ్రీనివాసాయ తే నమః. అస్యాం శుభతిథో అస్య దేవదేవస్య భగవతో నారాయణస్య శ్రియఃపతేః పురుషోత్తమస్య శ్రీమతు అఖిలాండ కోటి బ్రహ్మాండ నాయకస్య శ్రీభూమి నీలా సమేతస్య శ్రీ కళ్యాణ వెంకటేశ్వర స్వామినః ప్రీత్యర్థం సాక్షాత్కార వైభవోత్సవం కరిష్యమానః. ద్వితీయ దినే ప్రాతఃకాలే స్వామినః ప్రీత్యర్థం విశేష స్నపనాఖ్యం కరిష్యమానః. యజమానస్య రేజర్లగో మానాం క్షేమ స్థైర్య ధైర్య వీర్య విజయ అభయ ఆయు ఆరోగ్య ఐశ్వర్య అభివృద్ధ్యర్థం ధర్మార్థ కామ్యమోక్ష చతుర్విధ పురుషార్థ ఫల సిద్ధ్యర్థం స్వామినః ప్రీత్యర్థం విశేష స్నపనం ఆచార్య ముఖేన అహం కారయిష్యే సర్వం శ్రీ శ్రీనివాసార్పణం.
सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपाद स भूमिं विश्वतो वृत्वा अत्यदिष्टदशाङ्गुलम् पुरुष एवेदकं सर्वम् यद्भूतं यच्च भव्यम् उदामृतत्वस्यैषानः यदन्नेनातिरोहति एतावानस्य महिमा अतो ज्यायागश्च पुरुषः पादोश्च विश्वभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्ववधैत्पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वं व्यक्रामत् शासनानशने अभि अस्माद्विराडजायत विराजो अधिपुरुषः स जातो अश्चरिष्यत पश्चाद्भूमिमथो पुरः यत्पुरुषेण हविषा देवायज्ञमदन्वता वसन्तो अस्यासीदाज्यम् ग्रीष्म इद्मः शरदभिः सप्तास्यासन्वरिधयः ते सप्त समिधः कृताः देवायज्ञं तन्वानाः अपदन् पुरुषं पशुं यज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्ता साध्यादशयश्च ये तस्माद्यज्ञात् सर्वहुतः अमृतं पृषदाज्यं पशोगस्तागश्चक्रे वायव्यान् ग्राम्याश्च ये अस्माद्यज्ञात् सर्वहुतः सामानि जघ्निरे छन्दागुंसि जघ्निरे तस्मात् तस्मादजायत तस्मादश्व अजायन्त ये चोभयादतः गावो हजघ्निरे तस्मात् तस्माज्जाता अजावयः यत्पुरुषं यदधुः कतिधा व्यकल्पयन् मुखं किमस्य कौ बाहु कावूरुपादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः गुरु तदस्य यद्वैश्यः चन्द्रमा मनसो जातः मुखादिन्द्रश्चाग्निश्च
अंतरिक्षम् कृष्णोद्यो समवर्तत पद्भ्याम् भूमिर्दिशस्रोत्राद् तथा लोकागो अकल्पयन् वेदाहमेधम् पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विजित्य धीरः नामानि कृत्वाभिवदन यदास्ते धाता पुरस्ताद्यमुदा जहार प्रविद्वान् प्रदिशश्चतस्रः तमेवं विद्वानमृत इह भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् ते अनागं महिमानः सजन्ते यत्र पूर्वे साध्याः सन्ति देवा अभ्यसम्भूतः पृथिव्यैरसाच्च विश्वकर्मणः समवर्ततादि तस्य त्वष्टा विदधद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेदं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वानमृत इह भवति नान्यः पन्था विद्यते जनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिम् मरीचीनां पदमिच्छन्ति वेदसः यो देवेभ्य आदपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मये ऋषं ब्राह्मं जनयन्तः देवा अग्रे ददब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वसे ह्रीष्यते लक्ष्मीश्च पत्न्यो अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनो यात्तम् इष्टं मणिषाणः अमुं मनिषाना सर्वं मणिषाणः सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवं विश्वनारायणं देवमक्षरं परमं प्रभुम् विश्वतः परमं नित्यं विश्वनारायणगुं हरिं विश्वमे
वेदं पुरुषस्तद्विश्वमुपजीवति परिं विश्वस्यात्मेश्वरगो शाश्वतगो शिवमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायण परं ब्रह्म तत्त्वं नारायण परः नारायण परो ज्योतिरात्मा नारायण परः किञ्चित् जगज्जस्मिन् दृश्यते श्रूयते अन्तर्बहिश्च तत्सर्वं व्याप्य नारायण स्थितः अनन्तमव्ययं कविगुं समुद्रेन्दं विश्वजम्भुवं पद्मकोशप्रतीकाशकं हृदयं चाप्यधोमुखम् अथो निष्ट्याविदस्यान्तु नाभ्यामुपरि तिष्ठति हृदयं तद्विजानीयात् विश्वस्यायतनं महत् शिलावेत्तुलम्बत्याकोशसन्निभं तस्यान्ते सुशिरकं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितं तस्य मध्ये महानग्निर्विश्वाच्च विश्वतोमुखः उग्रभुग्भिभजन्तिष्ठन्नाहारमजर कविः स्थापयते सन्देहमापादतलमस्तकं तस्य मध्ये वह्निशिखा अनीयोध्वा व्यवस्थितः नीलतो यतमध्यस्था विद्युल्लेखे भास्वरा नीवरशोकबद्धं विभीताभास्या शिखाया मध्ये परमात्मा व्यवस्थितः स ब्रह्मा स शिवस्येन्द्रः सोऽक्षरः परमेश्वराट् सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् वरेदं विरूपाक्षं विश्वरूपाय वै नमः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् नोन्नगं वीर्याणि प्रवोचय्य पार्थिवानि विममे रजागुं श्रियो अस्कभायदुत्तरगधस्थं विचक्रमाणस्ते द्वारुकायो विष्णोरराढमसि विष्णो पृष्ठमसि विष्णो
स्नेत्रे स्तो विष्णो स्योरसि विष्णो ध्रुवमसि वैष्णवमसि विष्णवे त्वा तदस्य प्रियमभिपाथो अस्यारो यत्र देवयवो मदन्ति क्रमस्य स हि बन्धुरित्था विष्णो पदे परमे मध्वमुत्साह विष्णुस्तव वीर्याय ऋगोण भीमकुचरो गिरिष्ठायस्त्रिषु विक्रमणेषु धिक्षियन्ति भुवनानि विश्वा परोमात्रया तनुवा वृधाना ते महित्वमन्वश्नुवन्ति उभे देविद्भरजसे पृथिव्या विष्णो देवत्वं परमस्य वित्से चक्रमे पृथिवी भेष एता क्षेत्राय विष्णुर्मनसे दशस्यन् नृपासो अस्य गिरयो जनासः गुरुक्षितिगो सुजनिमाचकार देवः पृथिवी भेष एता क्षेत्राय विष्णुर्मनसे दशस्यन् ध्रुवासो अस्य गिरयो जनासः गुरुक्षितिगो सुजनिमाचकार देवः पृथिवी भेष एता चक्रमे शतर्च सम्महित्वा विष्णुरस्तु तव सस्तवीया गृह्यस्य स्थविरस्य नाम अतो देवा अवन्तु नो यतो विष्णुर्विचक्रमे पृथिव्या सप्तधामभिः इदं विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य भागं सुरे पदा विचक्रमे विष्णुर्गोपा अदाभ्यः ततो धर्माणि धारयन् विष्णो कर्माणि पश्यत यतो व्रतानि पस्पसे इन्द्रस्य युज्यः सखा तद्विष्णो परमं पदकं सदा पश्यन्ति सूरयः दिवि वचक्षुराददम् तद्विप्रासो विपन्यवो जागृवागो सस्यमिन्धते विष्णोर्यः परमं पदम् हिरण्यवर्णं हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मये लक्ष्मी जातवेदो ममावः आवह जातवेदो लक्ष्मीमणपगामिनी यस्यां हिरण्यं विन्देयङ्गामत्वं पुरुषाणाम् अश्वपूर्वां रथमध्याम् अस्तिनादप्रबोधिनी श्रियं देवीमुपह्वये श्रीर्मा देवीर्जुषताम् सोऽस्मिता हिरण्यप्राकारमात्रां
गुप्तान् तर्पयन्ति पद्मे स्थितां पद्मवर्णां त्वामिहोपक्वये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियल्लोके देवदुष्टामुदारां पद्मिनीं चरणमहं प्रपद्ये लक्ष्मीर्मेरस्यता त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽधबिल्वः फलानि तपसानुदन्तु मायान्तरायाश्च भाग्या लक्ष्मी उपैतुमान् देवसगकीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि रास्तेऽस्मिन् कीर्तिमृद्धिं दधातु मे लक्ष्मीर्नाशयाम्यहम् अभूतिमधमुद्दिं च सर्वान् निर्नुद मे गृहात् गन्धद्वारान्धुरादर्श नित्यपुष्टां करिष्यणि ईश्वरी सर्वभूतानां त्वामिहोपक्वये श्रियं मनसः काममागोदिं वाचः सत्यमसीमहि पशूनां रूपमन्नस्य मयि श्रेयतां यशः अर्धमेन प्रजा भूता मयि सम्भवगर्धमः श्रियं वासय मे कुले मातरं पद्ममालिनी आपसृजं कस्निग्धानि चिक्लीतवसमे गृहे देवी मातरं श्रियं वासय मे कुले यत्करिणी यस्ति पिङ्गलां पद्ममालिनी चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः आर्द्रां पुष्करिणीं पुष्टिं सुवर्णां हेममालिनी सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः महावः जातवेदो लक्ष्मीमनपगामिनी यस्यां हिरण्यं प्रबोधङ्गावो भास्योऽश्वा विन्देयं पुरुषानः पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मदलायताक्षी विश्वप्रिये विश्वमनोनुकूले त्वत्पादपद्मं मयि सन्निधत्स्व श्रिये जातश्रिय आनिर्याय श्रियं वयो जनितृभ्यो दधाति श्रियं वसाना अमृतत्वमायं भवन्ति सद्य सविता विदद्यो श्रिय एवैनं तच्छ्रिया मा दधाति सन्ततमृजावशकृत्यं सन्धत्यै सन्धीयते प्रजया पशुभिः य एवं वेद महादेव्ये च
विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात्। महादेव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात्। भूमिर्भूम्नाद्योर्वरिणान्तरिक्षं महित्वा उपस्थिते यदि ते किमन्नाथमन्ना जयादधे आयङ्गो पृष्टिरक्रमीदधन्मातरं पुनः पितरं च प्रयन्सुवः श्रद्धामविराजति वाक्पतङ्गाय शिश्रिये यस्य वहत्युभिः अस्य प्राणादपानत्यन्तश्चरति रोचना यक्षन्महिषः सुवः यत्त्वा क्रुद्धः परो वपमन्युना यदवर्त्या सुकल्पमग्ने दद्धव पुनस्तोद्दीपयामसि यत्ते मन्युपरोक्तस्य पृथिवीमनुदत्वसे आदित्या विश्वे तद्देवा वसवश्च समाभरन् मेधिनी देवी वसुन्धरा स्यात् वसुधा देवी वासवी ब्रह्मवर्चसः पितॄणां स्वोत्रं चक्षुर्मणः देवी हिरण्यगर्भिणी देवी प्रसोदरी सदने सत्यायने सीधा समुद्रवती सावित्री हनो देवी मह्यङ्गी धरणी महोद्विष्ठा शृङ्गे शृङ्गे यज्ञे यज्ञे विभीषणी इंद्रपत्नी यामिनी सुरसिजनिहा आयुमती जलशयनी श्रियन्धाराजा सत्यन्तो परिमेधिनी स्वपरिधत्तङ्गाय विष्णुपत्नी महे देवी माधवी माधवप्रिया लक्ष्मी प्रियसखी देवी नाम्यच्युतवल्लभा ॐ धनुर्धरायै विद्महे सर्वसिद्ध्यै च धीमहि तन्नो धरा प्रचोदयात्।
కోట్ మేళం. ఓం సహస్రశీర్షా పురుషః సహస్రాక్ష సహస్రపాద్ స భూమిం విశ్వతో వృత్వా అత్యతిష్టద్దశాంగుళం పురుష ఏవేదగుం సర్వం యద్భూతం యచ్చ భవ్యం ఉదామృతత్వస్యేషానః యదన్నేనాతిరోహతి ఏతావానస్య మహిమా అతో ధ్యాయాగచ్చ పురుషః పాదోస్య విశ్వభూతాని త్రిపాదస్యామృతం దివి త్రిపాదో ద్వౌదై పురుషః పాదోస్యేహ భవాత్ పునః తతో విశ్వం వ్యక్రామద్ శాసనానశనే అభి తస్మాత్ విరాజాయత విరాజో అధిపురుషః సదాతో అత్యరిచ్యత పశ్చాత్ భూమిమథో పురః యత్పురుషేణ హవిషా దేవాయజ్ఞమదన్వతా వసంతో అస్యాసీరాజ్యం గ్రీష్మ శరద్ధవిః పర్యాప్య అనంతరాయ సర్వస్తోమోదిరాత్రవత్తమమహద్భవతి ధర్మస్యాప్తి ధర్మస్య సిద్ధ్యై సర్వమేవ తేనాప్నోతి సర్వం జయతి. హరిః ఓం. గోవింద హరి గోవింద గోవింద హరి గోవింద.